प्रियव्रतस्य प्रियपुत्रभूतादाग्निध्रराजादुदितो हि नाभि त्वां दृष्टवान् इष्टदम् इष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं स्वतुल्यं सुतमर्थ्यमान स्वयं जनिष्येऽहमिति ब्रुवाणस्तिरोदधा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अध मेरुदेव्यां त्वमंशतो भूरुषभाभिधान लोकसामान्यगुणप्रभावप्रभाविता शेषजनप्रमोदा त्रिलोकी भृति राज्यभारं निधाय नाभिस्सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गत किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षाद् ववर्षनास्मिन् अजनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन द्व्यदधा सुवर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अधोद्वहन् आत्मरताशयोऽपि अजीजनस्तत्र शतं तनूजान् येषां क्षितीशो भरदोऽग्रजन्मा न वा भवन् योगिवरा नवान्ये त्वपालयन् भारतवर्ष सैका त्वशीतिस्तव शेषपुत्रा उक्त्वा सुतेभ्योऽधमुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतपारमहंस्य वृत्तिम् अथ जडोन्मत्तपिशाचर्याम् परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमान। विकारहीनो विचचार कृष्णां महीमहीनात्मरसाभिलीना शयुव्रतं गोमृगकाकचर्यां चिरं चरन्नाप्य परं स्वरूपं दवाहृताङ्गकुटगाचले त्वं तापान् वातनाधा जय जय श्रीराधे जय जय श्रीराधे जय जय श्रीराधे श्री गिरिधारी